श्रीसूक्तम्। हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रतां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गावश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीम् उपरुये श्रीर्मा देवी जुषतां। कासोस्फीतां हिरण्यप्राकारा आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपरुये श्रियम्। चन्द्रप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तव वृक्षो अथ बिल्वः। तस्य फलानि तपसानुदन्तु माया अन्तरायाश्च बाया अलक्ष्मीः। उपेतु मा देवसखा कीर्तिष्वमणिना सह प्रादुर्भूतोऽसुराष्टेऽस्मिन् कीर्तिर्मृद्धि ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपरुये श्रियम्। मनसाः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशाः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपसृजन्तु स्निग्धानि चिक्लितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्तां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्तां यष्करिणीं पुयष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्यः अश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यादाज्यम् अन्वहं सूक्तं पञ्चदश रुचं च श्रीकामः सततं जपेत्। इति श्रीसूक्तं सम्पूर्णम्।